अनेके जनाः सन्ति ये जीवने कदापि मन्दिरं न गतवन्तः। ते जीवने दिव्यवस्तूनां दूरं तिष्ठन्ति, न तु तेषाम् ईश्वरविषये विश्वासः न अस्ति इति कारणतः ते मन्दिरं न गच्छन्ति। मन्दिरविषयेषु ज्ञानाभावात्, यतः तेषां मातापितरौ बाल्ये मन्दिरं न गतवन्तौ। यदा मया एतत् उक्तं तदा कच्छन् अवदत्, ईश्वरं ज्ञातुं मन्दिरं गमनस्य आवश्यकता न अस्ति। सत्यं यद् यदि मनः निर्गुणभक्तिः प्रति उपतिष्ठति तर्हि मन्दिरस्य मूर्तिस्य वा आवश्यकता न अस्ति। परन्तु ये भक्तिस्य प्रथमपदम् अपि न प्राप्तवन्तः तेषां कृते मन्दिरदर्शनम् अनिवार्यम् अस्ति। अहं चिन्तयन् आसीत् यद् जीवने नामजपं विना दिवसः न भवेत्, मन्दिरदर्शनं विना जीवने अपि दिवसः न भवेत् इति।